ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरु चरण कमलेभ्यो नमः। ओम माता पितृभ्यां नमः। ओम कुलदेवताभ्यो नमः। ओम इष्ट देवताभ्यो नमः। श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। मेधा ऋषि का राजा सुरत और समाधि को भगवती की महिमा बताते हुए मधु कैटभ वध का प्रसंग सुनाना विनियोग करेंगे। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छंदः नंदा शक्ति रक्तदंतिका बीजम अग्निस्तत्वम ऋग्वेदः स्वरूपम श्री महाकाली प्रीत्यर्थे प्रथम चरित्र पाठे विनियोगः। ध्यान। ओम खड्गं चक्रगदेषु चापपरिगां चूलम्बुशुण्डिं शिरः शङ्खं सन्ददतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मादुतिमासपाददशकां सेवे महाकालिकां यामास्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमश्चण्डिकायै। ओम हें मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुकथ्यतेष्टमः निशामय तद उत्पत्तिं विस्तरात् गदतोमं महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवे स्वारोचिषे यन्त्रे पूर्वं चैत्रवंशसमुद्भवः सुरतोनां राजाभूत् समस्ते क्षितिमण्डले तस्य पाल्यतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुशत्रवो भूपः कोला विधवंशिनस्तदा तस्य तैर्भवद्युद्धमतिप्रबलदण्डिनः नयोनैरपि शतैर्युद्धे कोला विध्वंसविर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवत आक्रान्ता समाभागस्तैस्तदा प्रबलारिभिः अमत्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मिभिः कोशो बलं चाप्रितां तत्रापि स्वपुरे ततः ततो मृग्व्याजेन ऋष्वम्य स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्रमाश्राद्रीक्ष द्विजवर्यस्य मेधसः प्रशान्ता स्वपदा किरणं मुनिशिष्योपशोभितं तस्थौ किंचिच्च कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन्स्तस्मिन् मुनि आश्रमे सो अचिन्तयदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि ततः मद्भृत्यैस्तैर्सद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरी वशं जातः कान् भोगानुपलप्स्यते ये मम अनुगता नित्यं प्रसाधन भोजनैः अनुवृत्त्यं दुर्वं तेद्य कुर्वन्त्यमन्यन्महीभृताम् असम्यगव्ययशीलैस्तैः कुर्वद्भिः सततं वयं संचितासोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्च अन्यच्च सततां चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श स पृष्ठस्तेन कस्त्वं भो हेतुश्च गमने यत्र कः स शोक इव कस्मात्त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं पृत्तुवाच स तं वैश्यः प्रश्रयावन्तो नृपं वैश्य उवाच स्मादिर्नाम वैश्योः उत्पन्नो धनिनां कुले पुत्रधा
धारैर्निरस्तश्च धनलोभात् साधुभिः विहीनश्च धनैर्धारै पुत्रैराधाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च धाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृतः दुर्वृतः किं नु मे सुतः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रधाराधिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्यवाच एवमेत्यद्यथा प्राह भवान् स्मगतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पति स्वजन हार्दं च हार्दिते स्वे मे मनः किमेतन्नाभिजानामि जानामपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्मनस्तेषु प्रीतिषु निष्ठुरं मार्कण्डेयवाच ततस्तौ सहितो विप्रतं मुनिसम उपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु यथान्याहं यथाहारं तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतुर्वस्य पार्थिवौ राजोवाच भगवस्त्वामहं प्रष्टुम् इच्छामेकं वदस्व तत् दुःखाय न मे मनसा स्वचित्ताय ततां विना मम त्वं गतराजस्य राज्याङ्गेष्वखिलेष्वपि जानतो अपि यथा अगस्य किमेतन्मुनिशतम् अयं च निकृतः पुत्रैः धारैर्भृत्यैस्तथोजितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेस्तथाहं च द्वाप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग्यन्मो ज्ञानिनोरपि ममस्य च भवेत्येषा विवेकानन्दस्य मूढता ऋषिरुवाच ज्ञानम् अस्ति समस्तस्य जन्तोर्विषगोचरे विषश्च महाभाग्याति चैवं पृथक् पृथक् दिवान्दा प्राणिना केचित्रावन्तास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजः सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशु पक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यतेषां मृगपक्षिणां मनुष्याणां च यतेषां तुल्यमन्य तथोभयोः ज्ञाने अपि सति पश्यतान् पतङ्गान् छावचञ्चुषुः कर्मोक्षादृतान् मोहात् पीड्यानामपि क्षुधा मानुषा मनुजा व्याघ्रा सा विलासः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिता महामाया प्रभावेन संसार स्थितिकारिणा तन्नात्र विस्मयाकार्यो योगनिन्द्रा जगत्पते महामाया हृश्चेषा तया सम्मोह्यते जगत् ज्ञानीनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते तया विसृजते विश्वं जगते चराचरं सैषा प्रसन्ना नृणां प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतु भूता सनातनी संसार बंध हेतुश्च सैव सर्वेश्वरी राजोवाच भगवन् कायसा देवी महामायेति यां भवान् ब्रवीति कत उत्पन्ना सा क्रमश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदम्बर ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां देवानां करिसिद्ध्यार्थमाविर्भवति सा यदा उत्पन्नेषि तदा लोके सा नित्यापि भिधीयते योगनिन्द्रां यदा विष्णुर्जगते कारणविकृते आस्थिर्यशेषमवजत्कल्पान्ते भगवान् प्रभुः तदा द्वा असुरो घोरो विख्यातो
मधुकैटभो विष्णुकर्णमलोद्भूतौ हन्तुं ब्राह्मणम् उद्यतौ स नाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसरोचोग्रो प्रसुप्तं च जनार्दनं तुष्टावयोगनिन्द्रां तामेका हृदयस्थितः विबोधन अर्थाय हरे हरिनेत्रकृतलायं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निन्द्रां भगवतीं विष्णुर्तुलां ते सह प्रभुः ब्रह्मो वा त्वं स्वाहा त्वं सुधात्मिः वष्ट्कारः सुरात्मिका सुधात्मक श्रेय नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुचार्य विशेषता तुमेव संध्या सावित्री त्वं देवी जननी परा त्वयैतद्दारिते विश्वं त्वयैतत्सृजते जगत् त्वयैतत्पाल्यते देवी त्वमस्सन्नते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा पालने तथा संगृहीतिरूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोवाच भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरीस्त्वं हरिस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिः स्वं क्षान्ते क्षान्तिरेव च खड्गिनी शूलिनी गोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुषुंडी परिगायुधा सौम्य सौम्यतरा से सौम्यवती सुंदरी परापराणम परमा तुमे परमेश्वरी यत्किंचित् क्वचित् वस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं नु स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पत्यतयो जगत सोऽपि निन्द्रावसंनीतः कस्त्वं स्तोतुमीश्वरः विष्णु श्रीर्ग्रहणम् अहमिमाशयनुव च कारितास्ते तो तस्त्वं कस्तोत्वं शक्तिमान् भवेत् सात्मित्थं प्रभावैः स्वैरुद्धारै देवी संस्तुता मोहितो दुरादर्शा असुरो मधुकैटभो प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरो ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णुः प्रबोधन अर्थाय निहन्तुं मधुकैटभो नेत्रास्य नासिका बाहु हृदयस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो अव्यक्तजन्मनः उतस्थौ च जगन्नाथस्तया मुक्तो जनार्दन एकार्णवे सानया तथा सदृशे च तौ मधुकैटभो दुरात्मानावति वीर्य पराक्रमो क्रोधरक्तेक्ष्णावन्तुं ब्राह्मणं जनितोद्यमौ समुत्थाय ततस्ताभ्यं युयुधे भगवान् हरिः पंचवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यति बलोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरोस्मत्तो वीर्यतामिति केशवम् श्री भगवान् वाच भवेतमद्य मे तुष्टौ मम बध्य उभावपि किमेन्येन वरेणात्र एता वृद्धि वृतं मम ऋषिरुवाच वाञ्छिताभ्यामिति तथा सर्वमापोमयं जगत् विलोक्य ताभ्यं गदितो भगवान् कमले अक्षणः वावहं जैनो यत्रोर्सलिलेन सलिल परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रणवैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा सत्तुता स्वयं प्रभावमस्या देव्यास्तु भूय शृणु वदामि ते ओम हें श्री मार्कंडेय पुराणे सावर्णिके मनवंतरे देवी महात्म्ये प्रथमोऽध्यायः ओम तत्सत्।